भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान्
विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय।
गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो
मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय
मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। मङ्गलं भगवान्
विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय
भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः
गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते
गरुणध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मङ्गलं भगवान् विष्णुः मङ्गलं गरुडध्वजः